अस्तु, वयं सप्त श्लोकान् पठितवन्तः। इतः परम् अष्टमः श्लोकः। एष ब्रह्मा च विष्णुश्च तदपि अष्टमः श्लोकः अपि अभवत्। इतः परं नवमः श्लोकः। अत्र सूर्यस्य विशेषणान्येव सन्ति। इत्युक्ते विशेषणानि इत्युक्ते तत्र एकैकेनापि विशेषणेन सूर्यस्य एकैकः गुणः उच्यते। एकैकः विशिष्टः गुणः उच्यते एकैकेनापि विशेषणेन। अस्तु। एवमेव इतः परं सर्वेषामपि देवानां समावेशः सूर्ये एव अस्ति। इत्युक्ते सूर्यस्य विभिन्नानि स्वरूपाणि, सूर्यः एव इन्द्रः, सूर्यः एव विष्णुः, सूर्यः एव शिवः इत्येवं सर्वमपि सूर्यमयम् इत्येवं रीत्या सूर्यस्य वर्णनं क्रियते अग्रिमश्लोकेन। पितरो वसवः साध्याः ह्यश्विनो मरुतो मनुः वायुर्वह्निः प्रजा प्राणः ऋतुकर्ता प्रभाकरः। तत्र कुत्रचित् विसर्गस्य लोपः कृतः। इत्युक्ते तत्र सन्धिकृतः इति कारणेन विसर्गस्य लोपः जातः। यथा तत्र पितरः वसवाध्याः इत्यत्र विसर्गः वस्तुतः अस्ति, किन्तु तस्य लोपः जातः। सन्धिकृतः इति कारणेन लोपं कृतवन्तः। साध्याः हि अश्विनौ मरुतः मनुः इत्येवं तत्र विच्छेदः करणीयः। वायुः वह्निः प्रजा प्राणः ऋतुकर्ता प्रभाकरः। प्रजाप्राणः इत्यत्रापि वस्तुतः विसर्गः अस्ति। अग्रे ऋ इति स्वरवर्णः आगतः, तेन कारणेन तस्य लोपः भवति। कोऽपि स्वरवर्णः अथवा किमपि मृदुव्यञ्जनं तत्र विसर्गात् परं यदि भवति तर्हि तत्र विसर्गस्य लोपः भवति। इति नियमानुगुणं तत्र प्रजाप्राण ऋतुकर्ता इत्येवं सन्धियुक्तं रूपं जातम्। पूर्वत्रापि साध्या ह्यश्विनौ इत्यत्रापि तत्रापि हकारः अस्ति, विसर्गानन्तरं हकारः अस्ति, तदेकं मृदुव्यञ्जनं। तस्मात् कारणात् तत्रापि विसर्गस्य लोपः जातः, साध्या ह्यश्विनौ इत्येवम्। अत्र सूर्यः एव पितरः, सूर्यः एव वसवः, सूर्यः एव साध्याः, सूर्यः एव अश्विनौ, सूर्यः एव मरुतः इत्येवं तत्र विभिन्नानां देवानां सूर्यस्वरूपत्वम् उच्यते। तत्र आदौ पितरः, पितरः इत्युक्ते पितृदेवताः। अत्र एते सर्वेपि देवतानां विविधाः प्रकाराः। एतद्वयं कथं वक्तुं शक्नुमः इत्युक्ते तत्र पितरः इत्युक्ते ये मनुष्याः आसन् ते मरणानन्तरं तत्र पितृलोकं ये प्राप्तवन्तः तत्र विद्यमानाः तेपि पितृदेवाः इति परिगण्यन्ते। देवतासु तेषामपि अन्तर्भावः अस्ति। तथैव वसवः, वसवः इति देवतानाम् अपरः कश्चन प्रभेदः। तत्र देवतासु अपि अनेके गणाः सन्ति। यथा वयम् अत्र कम्युनिटी इति वदामः मनुष्येषु, तथा देवेष्वपि अनेकानि कम्युनिटीस् सन्ति। तत्र वसवः इति केचन, किन्तु तत्र कम्युनिटी इत्युक्ते तत्र केवलम् एकैकस्मिन्नपि गणे निर्दिष्टसङ्ख्याकाः देवाः भवन्ति। यथा तत्र वसवः केवलम् 8 जनाः, तस्मिन् गणे केवलम् 8 एव देवाः सन्ति, 8 देवताः सन्ति। तथैव साध्याः, साध्याः इत्यपि देवतानाम् अन्यः कश्चन गणः। इत्युक्ते तस्मिन् गणेपि कति जनाः सन्ति इति अहं न जानामि। आहत्य देवतानाम् अपरः कश्चन प्रभेदः। अश्विनौ तत्र द्वौ एव, यमलौ तौ, यमलौ इत्युक्ते ट्विन्स्।
तत्र सामान्यतः वयम् अश्विनी देवतौ अश्विनी देवते इति वयं वदामः। तत्र वस्तुतः अश्विनौ इति पुंलिङ्गशब्दः, अश्विन इति अकारान्त पुंलिङ्गशब्दः सः। तत् कन्नडे कथम् ईकारान्तं जातम् इति अहं न जानामि, तेलुगुभाषायां कथम् इति अपि न जानामि। तत्रापि अश्विनी इति वदन्ति वा? वस्तुतः अकारान्तशब्दः अश्विनौ इति, पुरुषौ तौ। स्त्रीदेवते न, अपि तु पुरुषदेवते स्तः। एवञ्च साध्या हि अश्विनौ मरुतः, मरुतः आहत्य 7, तेषां गणे 7 जनाः सन्ति। मरुतः इति तत्र मरुत् इति तकारान्तशब्दः, मरुत् मरुतौ मरुतः बहुवचनं तत्। मनुः, मनुः इति तत्र प्रसिद्धः यः वैवस्वतमनुः अस्ति सः एव। तत्र आहत्य 14 मनवः सन्ति, तेषु अन्यतमः मनुः इति। वायुः इत्युक्ते सूर्यः एव मरुतः, सूर्यः एव मनुः, सूर्यः एव साध्याः, सूर्यः एव अश्विनौ इत्येवम् उच्यते अत्र। इत्युक्ते सर्वेपि देवाः सूर्यस्वरूपाः इति। अग्रे सूर्यः एव वायुः, सूर्यः एव वह्निः इत्युक्ते अग्निः, सूर्यः एव प्रजाप्राणः, प्रजाप्राणः इति तत्र प्राणदेवः यः अस्ति सः। तथैव एवमेव एषः ऋतुकर्ता अस्ति। सूर्यस्य अपरमेकं विशेषणं ऋतुकर्ता इति। षण्णां ऋतूनां कर्ता सः एव, इत्युक्ते तस्य सञ्चारेणैव 6 ऋतवः जायन्ते। ऋतुपरिवर्तनं तस्य सञ्चारकारणेनैव भवति। प्रभाकरः, प्रभायाः करः प्रभाकरः इत्युक्ते तत्र प्रभायाः उत्पत्तिं सः एव करोति। इत्येवं विविधस्वरूपः भवति सूर्यः। विविधानां देवतानां स्वरूपेण सूर्यः एव वस्तुतः सर्वत्र अस्ति इति अत्र उच्यते। अत्र कारणं किम्, एवं किमर्थम् उच्यते इत्युक्ते इदानीं वसवः इत्यस्ति उदाहरणार्थं। वसुः इत्युक्ते वस्तुतः सम्पत् इत्यर्थः। सम्पदः प्रतिनिधिभूताः देवाः वसवः। सूर्यः अपि सम्पदः प्रतिनिधिभूतः इति कारणेन सूर्योऽपि वसुः इति परिगण्यते। तथैव साध्याः, तत्र तेषां वैशिष्ट्यं किमिति अहं न जानामि, किन्तु देवतानाम् अपरः कश्चन प्रकारः अश्विनौ। अश्विनौ वस्तुतः देववैद्यौ इति उच्यते। तत्र सर्वत्रापि तत् विशिष्य देवेषु कस्य कस्य किं किं कार्यम् इति तत्र निर्दिष्टं भवति। एकैकः देवः एकैकस्य प्रतिनिधिः भवति। यथा इन्द्रः इन्द्रियाणाम् अधिपतिः इत्येवं रीत्या। अपि च एकैकस्यापि देवस्य एकैकस्याः दिशः आधिपत्यं दत्तं, पूर्वस्याः दिशः इन्द्रः अधिपतिः इत्येवं रीत्या। एवं एकैकस्यापि देवस्य एकैकं वैशिष्ट्यं भवति। तथा अश्विनयोः वैशिष्ट्यं किमित्युक्ते तौ देववैद्यौ। सूर्यः अपि लोकस्य रोगं नाशयति, लोकस्य चिकित्सां करोति इति कारणेन सूर्यः अपि तत्र अश्विनौ इव, तत्र अश्विनौ इव इति नोच्यते, अपि तु साक्षात् अश्विनौ इत्येव उच्यते। तत्र सूर्यस्य किरणैः तत्र देहस्य पोषणं कथं भवति इत्यादि तु वयं जानीमः। अतः अश्विनस्वरूपः इत्यपि अत्र स्वीकृतं। मरुतः, मरुतः इति देवतानाम् अपरः प्रभेदः। तत्र मरुत् इत्यस्य वायुः इत्यपि अर्थः अस्ति। पुनः तत्र वायुः इत्युक्तं
अतः तत्र वस्तुतः वायुः इति भिन्नः, सप्तमरुतः भिन्नाः भवन्ति। अग्रिमं तु प्रजाप्राणः, सर्वासां प्रजानां प्राणः कथम् इति तु वयं जानीमः। ऋतुकर्ता प्रभाकरः, एतत् सर्वं प्रसिद्धमेव। इति एवं सूर्यस्य विविधानि स्वरूपाणि अत्र उक्तानि। अग्रे आदित्यः सविता सूर्यः खगः पूषागभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। आदित्यः इति सूर्यस्य एकं नाम। इदानीं सूर्यस्य विविधानि नामानि उच्यन्ते। एतानि नामानि सूर्यस्य सर्वत्र प्रसिद्धान्येव। अमरकोशेऽपि एतानि सर्वाणि नामानि दत्तानि। अदितेः अपत्यम् आदित्यः इति, अदितेः पुत्रः। अदितिः इति वस्तुतः सर्वेषां देवानां माता इति परिगण्यते। कश्यपब्रह्मणः, कश्यपप्रजापतेः पत्नी अदितिः, तस्याः पुत्राः सर्वे देवाः। सूर्योऽपि तस्याः पुत्रः इति कारणेन सूर्योऽपि आदित्यः। सविता, सविता इति सवितृ इति शब्दः अत्र ऋकारान्त पुंलिङ्गशब्दः। यः सूते सः सविता। सूते इत्युक्ते डेलिवर् करोति इति। द वन हू डेलिवर्स् इस् सविता। तर्हि किं सः सूते इत्युक्ते सम्पूर्णस्य जगतः एव सः किं सम्पूर्णं जगदेव सः सूते, अथवा सम्पूर्णायाः सम्पदः एव सवनं करोति इति कारणेन सः सविता। सूर्यः एतत्तु प्रसिद्धमेव। खगः, खगः इत्युक्ते यः आकाशे सञ्चरति सः। खम् आकाशं, तत्र गच्छति इति खगः। खे गच्छति इति खगः। वस्तुतः पक्षिणामपि खगः इति पदमस्ति। पक्षिणः अपि आकाशे सञ्चरन्ति इति कारणेन पक्षिणः अपि खगाः इति उच्यन्ते। सूर्योऽपि आकाशे सञ्चरति इत्यतः सूर्योऽपि खगः। पूषा, यः पोषयति सः पूषा इति। अत्र पूषन् इति शब्दः नकारान्तः शब्दः एषः। पूषा पूषाणौ पूषाणः इति। पूषा पूषाणौ पूषाणः, पूषाणं पूषाणौ पूष्णः। अग्रे पूष्णा पूषभ्यां पूषभिः, पूष्णे पूषभ्यां पूषभ्यः, पूष्णः पूषभ्यां पूषभ्यः, पूष्णः पूष्णोः पूष्णां, पूष्णि पूष्णोः पूषसु इत्येवं तस्य रूपाणि भवन्ति। तत्र पूर्वस्मिन् श्लोके कस्यापि शब्दस्य सर्वासु विभक्तिषु रूपाण्यपेक्षितानि चेत् तत्र वसवः इत्यत्र वस्तुतः वसुः इति उकारान्तशब्दः सः। वसुः वसु वसवः, वसुं वसु वसून् इति गुरुशब्दस्य रूपाणि इव। तत्र कोऽपि क्लेशः नास्ति। पितरः इति तु तत्तु प्रसिद्धः एव, प्रसिद्धः शब्दः। मरुतः, तत्र मरुत् इति शब्दः। मरुत् मरुतौ मरुतः, मरुतं मरुतौ मरुतः, मरुता मरुद्भ्यां मरुद्भिः, तदपि प्रसिद्धमेव। अन्यः कोऽपि तत्र विशिष्टशब्दः नास्ति। अस्तु, अत्र पूषा इत्येतत् नकारान्तं। गभस्तिमान्, अग्रे गभस्तिः इत्युक्ते किरणः इत्यर्थः। तर्हि गभस्तिमान् इत्युक्ते किरणवान्। गभस्तयः अस्मिन् सन्ति इति गभस्तिमान्। गभस्तिमत् इति तकारान्तशब्दः प्रथमान्तं रूपं भवति गभस्तिमान् इति। गभस्तिमान्, गभस्तिमन्तौ, गभस्तिमन्तः। बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः इव। अनन्तरं सुवर्णसदृशः।
सुवर्णेन सदृशः इत्युक्ते तत्र सूर्यस्य वर्णः अपि तादृशः भवति इति कारणेन सुवर्णस्य इव सूर्यस्यापि वर्णः भवति इत्यतः सूर्यः सुवर्णसदृशः। भानुः एतदपि प्रसिद्धमेव तस्य पदं। हिरण्यरेताः अत्र हिरण्यरेताः इति शब्दः वस्तुतः। शब्दः इत्युक्ते अत्र विद्यमानः शब्दः इत्युक्ते तत्र विसर्गस्य लोपः जातः। अग्रे दकारः तन्नाम दकारः मृदुव्यञ्जनमस्ति इति कारणेन हिरण्यरेताः इत्यत्र विद्यमानस्य विसर्गस्य लोपः जातः। हिरण्यरेतस् इति सकारान्तं प्रातिपदिकम् एतत्। यथा चन्द्रमस् इति अस्ति तथा चन्द्रमाः चन्द्रमसौ चन्द्रमसः इति तत्र अस्ति खलु तथैव अत्रापि हिरण्यरेताः हिरण्यरेतसौ हिरण्यरेतसः इत्येवं रूपाणि भवन्ति। हिरण्यरेतसं हिरण्यरेतसौ हिरण्यरेतसः हिरण्यरेतसा हिरण्यरेतोभ्यां हिरण्यरेतोभिः हिरण्यरेतसे हिरण्यरेतोभ्यां हिरण्यरेतोभ्यः हिरण्यरेतसः हिरण्यरेतोभ्यां हिरण्यरेतोभ्यः हिरण्यरेतसः हिरण्यरेतसोः हिरण्यरेतसां हिरण्यरेतसि हिरण्यरेतसोः हिरण्यरेतस्सु। दिवाकरः अग्रे। एतत्तु दिवाकरः इति एतदपि पदं प्रसिद्धमेव अस्ति। दिवाकरः दिवाकरः इति दिवा इति वस्तुतः अव्ययमस्ति अतः दिवायाः इति अस्माभिः न वक्तव्यं। तत्र दिव् इति शब्दः सः भिन्नः। द्यौः दिवौ दिवः दिवं दिवौ दिवः दिवा द्युभ्यां द्युभिः इति तत्र यानि रूपाणि सन्ति तत्र दिवा इति तृतीया विभक्तौ एकवचने भवति दिवा इति, किन्तु अत्र तत्पदं नास्ति। अत्र तु दिवा इति यत् अव्ययमस्ति तत् प्रयुक्तम् अतः तस्य विभक्तिरूपाणि न भवन्ति। दिवा इत्यस्य दिवायाः इति दिवा इत्यस्य षष्ठीविभक्तिः वक्तव्या चेत् दिवायाः इति न वक्तव्यं, दिवा इत्येव भवति। एवञ्च सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः। अस्तु। ततः परं हरिदश्वः सहस्रार्चिः सप्तसप्तिः मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्तण्ड अंशुमान्। अत्र वस्तुतः मार्तण्ड इति भवेत् इति अहं चिन्तयामि। मार्ताण्डः इति वस्तुतः वयं अस्माकं प्रादेशिकभाषासु मार्ताण्ड इत्यस्य प्रयोगं कुर्मः। मार्तण्डः इति वस्तुतः पदं। मार्तण्डः इति सूर्यस्य अपरमेकं नाम तावदेव। हरिदश्वः हरिदश्वः इति अपरः कश्चन शब्दः तस्य विशेषणत्वेन प्रयुक्तः। हरित् इति शब्दस्य हरिद्वर्णीयः ग्रीन् कलर्ड इत्यर्थः। हरितः अश्वाः यस्य सः हरिदश्वः इति तथा विग्रहवाक्यम्। इत्युक्ते सूर्यस्य अश्वाः हरितवर्णीयाः सन्ति। तत्र तस्मिन्नर्थे हरित इत्यपि अकारान्तशब्दोऽप्यस्ति, हरित् इति तकारान्तशब्दोऽप्यस्ति। हरितः हरितौ हरिताः इति तत्र अकारान्तः हरितशब्दः। हरित् हरितौ हरितः इत्यत्र तकारान्तः हरित् शब्दः। अत्र तकारान्तः शब्दः स्वीकृतः हरिदश्वः इत्यत्र। रूपाणि तु
तकारान्तस्य मरुत् शब्दस्य यथा रूपाणि उक्तानि तथैव एतस्यापि। अनन्तरं सहस्रार्चिः। अर्चिः इत्यस्य अत्र किरणः इत्यर्थः। तत्र सूर्यस्य बहुषु नामसु किरणः इत्येतम् अर्थं स्वीकृत्य बहूनि पदानि प्रयुक्तानि। तैः बहुभिः पदैः सह समासोऽपि कृतः। तथा बहूनि समस्तपदानि सूर्यस्य विशेषणत्वेन प्रयुज्यन्ते। पूर्वं तत्र गभस्तिः इति शब्दः स्वीकृतः। गभस्तिमान् इति पदं तत्र प्रयुक्तम्। सहस्रकरः इति पूर्वं प्रायः आगतं स्यात्। करः इति शब्दस्य पुनः किरणः इत्यर्थः। एवं रश्मिमान् इति पूर्वमागतं। रश्मिः इत्यस्यापि पुनः किरणः इत्यर्थः। इत्येवं किरणः इत्यस्मिन् अर्थे ये शब्दाः सन्ति पर्यायवाचकाः शब्दाः किरणः इत्यर्थे ये पर्यायवाचकाः शब्दाः सन्ति तान् शब्दान् स्वीकृत्य समासद्वारा तद्धितान्त रूपद्वारा सूर्यस्य विशेषणानि अत्र वदन्ति। अत्रापि सहस्रार्चिः इति तादृशमेव एकं पदम्। अर्चिः इति शब्दस्य किरणः इत्यर्थः। तर्हि सहस्रम् अर्चींषि यस्य सः सहस्रार्चिः इति। अत्र अर्चिः इति शब्दः वस्तुतः अर्चिस् इति सकारान्तः नपुंसकलिङ्गशब्दः। अर्चिः अर्चिषि अर्चींषि तत्र अर्चिषि अर्चींषि इति तत्र षकारः अस्ति। किन्तु इदानीम् अत्र सहस्रार्चिः इति शब्दः नपुंसकलिङ्गे न भवति अपितु पुंलिङ्गे भवति। किमर्थं? सूर्यस्य विशेषणं। सहस्रार्चिः सहस्रार्चिषौ सहस्रार्चिषः इति एवं रूपाणि भवन्ति। अस्तु, एतस्यापि रूपाणि सर्वाणि रूपाणि एकवारं वदामि। सहस्रार्चिः सहस्रार्चिषौ सहस्रार्चिषः सहस्रार्चिषं सहस्रार्चिषौ सहस्रार्चिषः सहस्रार्चिषा सहस्रार्चिर्भ्यां क्षम्यताम् अर्चिः अर्चिषा अर्चिर्भ्यां सत्यं तत्र रेफद्वयम् आगच्छति। तत्र सहस्रार्चिर्भ्याम् इति भवति। सहस्रार्चिषा सहस्रार्चिर्भ्यां सहस्रार्चिर्भिः सहस्रार्चिषे सहस्रार्चिर्भ्यां सहस्रार्चिर्भ्यः सहस्रार्चिषः सहस्रार्चिर्भ्यां सहस्रार्चिर्भ्यः सहस्रार्चिषः सहस्रार्चिषोः सहस्रार्चिषां सहस्रार्चिषि सहस्रार्चिषोः सहस्रार्चिषु। सहस्रार्चिषु इत्यत्र तत्र अन्तिमः रेफः तत्र नास्ति। तस्मिन् स्थाने षकारः एव भवति। इत्युक्ते तत्र सहस्रार्चिषु इत्यत्र षकारद्वित्वं भवति। अथवा विसर्गं लिखित्वा ततः परं षकारः अपि लेखितुं शक्यते। सहस्रार्चि इति लिखित्वा पश्चात् विसर्गं लिखित्वा पश्चात् षु इति लेखितुं शक्यते। एवम् उभयथापि तत्र रूपमस्ति। एवम् एतानि रूपाणि वदामः चेत् अस्माकं जिह्वा सम्यक् चलति। अस्माकं मुखे अस्माकं जिह्वायाः सम्यक् व्यायामः भवति, सम्यक् एक्सर्सैस् भवति। अपि च सूर्यस्य स्मरणमपि भवति। तत्र उच्चारणे येषां क्लेशः अस्ति तेषां कृते अभ्यासार्थम् अयं कश्चन उत्तमः उपायः। किम् इत्युक्ते एतादृशाः शब्दाः स्वीकरणीयाः। येषां शब्दानां रूपाणि अतीव प्रयासेन वक्तव्यानि भवन्ति। यथा इदानीम् एषः एव शब्दः, तत्र रेफद्वयम् आगतम् इति कारणेन तेषाम् उच्चारणे कश्चन प्रयासः अपेक्षितः। सहस्रार्चिषा सहस्रार्चिर्भ्यां सहस्रार्चिर्भिः इत्यादिषु।
एवं बहूनि पदानि सन्ति एतादृशानि। यत्किमपि इदानीं कर्ता इति अस्ति, कर्त्रा कर्तृभ्यां कर्तृभिः, कर्त्रे कर्तृभ्यां कर्तृभ्यः, तत्र सर्वत्रापि रेफः वारद्वयं, रेफः एकवारं, ततः परं ऋकारः, सोऽपि रेफसदृशः इति कारणेन तत्र द्वयोः तत्र अविलम्बेन उच्चारणं, मध्ये यद्यपि मध्ये एकः वर्णः अस्ति तथापि तत्र रेफः ततः परं ऋकारः इत्येतौ द्वौ समीपे स्तः इति कारणेन उच्चारणेऽपि तत्र विलम्बः न भवति, अविलम्बेन उच्चारणीयं भवति। तत्रापि कश्चन प्रयासः अपेक्षितः। एवम् एतादृशानां शब्दानां सर्वाणि रूपाणि वदामः चेत् अस्माकं जिह्वायाः अपि अभ्यासः, तन्नाम जिह्वायाः व्यायामः भवति इति एकः अयं कश्चन उपायः अस्माकम् उच्चारणशुद्ध्यर्थम्, उच्चारणसामर्थ्यस्य वर्धनार्थम् अयं कश्चन उपायः। अग्रे सप्तसप्तिः इति एकं पदं। सप्त सप्तयः यस्य सः सप्तसप्तिः इति। तत्र सप्तिः इति शब्दस्य अत्र अश्वः इति अर्थः दत्तः। तर्हि सप्तसप्तिः इत्युक्ते यस्य सप्त अश्वाः सन्ति सः। सूर्यस्य सप्त अश्वाः इति प्रसिद्धम्। मरीचिमान्, पुनः मरीचिः इति किरणः इत्यस्मिन् अर्थे अपरः शब्दः। अतः मरीचिमान् इत्युक्ते मरीचयः अस्मिन् सन्ति इति मरीचिमान्। तिमिरोन्मथनः, तिमिरस्य उन्मथनः। तिमिरः तिमिरम् इत्युक्ते अन्धकारः, तिमिरम् इति शब्दः अन्धकारः। तस्य तिमिरस्य उन्मथनः इत्युक्ते निवारकः। तिमिरोन्मथनः एषः अकारान्तशब्दः एव। शम्भुः उकारान्तशब्दः। त्वष्टा, अत्र त्वष्ट्र इति शब्दः। एते सर्वे सूर्यस्य पर्यायवाचकाः शब्दाः। त्वष्ट्र इति शब्दः, त्वष्टा त्वष्टारौ त्वष्टारः, त्वष्टारं त्वष्टारौ त्वष्ट्रून् त्वष्ट्रा त्वष्ट्रभ्यां त्वष्ट्रभिः। अत्रापि पश्यन्तु, षकारः ततः परं टकारः ततः परं ऋकारः। एते सर्वेपि वस्तुतः उच्चारणे क्लेशं जनयन्ति। एते सर्वेपि वर्णाः क्लेशजनकाः उच्चारणे। तादृशाः एव शब्दाः तत्र क्रमेण आगच्छन्ति इति कारणेन एतस्य शब्दस्य उच्चारणेऽपि महान् प्रयासः अपेक्षितः। त्वष्टा, मार्तण्डः, मार्तण्डः इति एषः अकारान्तशब्दः एव। अंशुमान्, अंशवः किरणाः, अंशुः अंशु अंशवः, पुनः तत्र किरणवाचकः शब्दः एषोऽपि। अंशवः अस्मिन् सन्ति इति अंशुमान् इत्यपि तत्र अंशुमत् इति तकारान्तशब्दः। अंशुमान् अंशुमन्तौ अंशुमन्तः इति रूपाणि। अत्र एतेषु कोऽपि सन्देहः अस्ति चेत् कृपया पृच्छन्तु। तत्र अत्र तु मध्ये मध्ये अपि प्रष्टुं शक्नुवन्ति वस्तुतः। इत्युक्ते सन्देहाः कति सन्ति इत्याधारेण अहम् अग्रे पुनः कियत् वक्तव्यम् इति तथा चिन्तयामि। अतः एतेषु जयश्री, मरुत् and वायु भिन्नाः वा? वस्तुतः वायुः इति भिन्नः, मरुतः इति सप्त देवाः सन्ति, ते वस्तुतः भिन्नाः। मारुति that is different or Marut and कः मारुतिः इति वा? from wind only the Maruti word comes, no? Marut.
मरुत् इति शब्दः मारुतः इति शब्दः वायुः इत्यस्मिन् अर्थे भवतः, किन्तु मारुतिः इति शब्दः भिन्नः। मारुतिः इत्युक्ते मरुतः पुत्रः हनुमान् मरुतस्य हनुमान्। अपत्यं हा। बट मरुत् इस् वायु एंड मरुत् आर् भिन्नः भवति वा? न, वस्तुतः वायोः पर्यायवाचकशब्दरूपेण मरुत् इति अस्ति। वायोः बहुषु पर्यायवाचकशब्देषु मरुत् इत्यस्ति, मारुतः इत्यस्ति। किन्तु एते सप्तदेवाः ये सन्ति तेषां यः गणः अस्ति तेषामपि मरुत् इति नाम अस्ति, तद् भिन्नमेव, तत्र वायुः इत्यर्थः नास्ति। Because Vayu is coming again after that. सत्यं सत्यं सत्यम्। अतः तेषां सप्तानां देवानां यः गणः अस्ति तस्य गणस्य मरुत् इति नाम। इत्युक्ते तस्मिन् गणे विद्यमानाः सप्तदेवाः सप्तमरुतः इति उच्यन्ते। महोदय, अत्र कापि कथा वर्तते खलु मरुत् इति विषये? दितेः पुराणस्य कथा वा? पुराणस्य कथा। तत्र न जानामि। दितेः गर्भस्थ शिशोः छेदनं करोति इन्द्रः, तथा मारुद इति वदति, ततः मरुत् इति पदम् आगतम् इति कदापि श्रुतं। भवितुं स्यात्। अहं कथं न जानामि। देवतानां तत्र कथास्तु भवन्त्येव पुराणेषु, अतः एतस्यापि सम्बद्धा काचित् कथा स्यादेव। महोदय, तत्र शम्भुः इति पदस्य विग्रहवाक्यं कथं? तत्र तु शं ददाति इति शम्भुः इति। महोदय, नमस्ते महोदय, वदतु। नमस्ते। I have two doubts here. In Archishman, okay. So you said the Archihi and Archis, okay. Similarly, Haridaswaha, it is either Haritaha or Harit with Akaranda Pullingam or Takaranda Napumsakalingam, okay. So here, the meaning wise, are they equivalent, Haritaha and Harit? Similarly, Archihi and Archis, are they equivalent in meaning? तत्र वस्तुतः अर्चिः अर्चिस् इति शब्दद्वयं नास्ति, एकः एव शब्दः तत्र। अर्चिस् इति प्रातिपदिकम्, अर्चिः इति तस्य प्रथमाविभक्त्यन्तं रूपम्। ओके, अंडरस्टूड। यथा मनस् इति अस्ति, तस्य मनः इति प्रथमाविभक्तौ, तथा अर्चिः अर्चिस् इति सकारान्तं प्रातिपदिकम्। ओके। किन्तु हरित् हरित इति पृथक् भिन्नौ शब्दौ एतौ द्वौ अपि। तत्र हरितः हरितौ हरिताः इति एषः हरित इति अकारान्तशब्दः, प्रातिपदिकम् अकारान्तं, सः शब्दः भिन्नः। हरित् इति तकारान्तशब्दः अपि अस्ति। हरित् हरितौ हरितः, हरितं हरितौ हरितः इति यथा मरुत् इति भवति तथैव एतस्यापि रूपाणि भवन्ति। अतः अर्थात् एकमेव भविष्यति, अर्थः समानः एव। अर्थः समानः, किन्तु शब्दौ भिन्नौ। तत्र अर्चिः इत्यत्र अर्चिस् इति प्रातिपदिकं, तस्यैव प्रथमान्तं रूपम् अर्चिः इति। अतः तत्र शब्दद्वयं नास्ति, एकः एव शब्दः। अत्र तु शब्दद्वयम् अस्ति, किन्तु अर्थः समानः। Okay, here Haridaswaha, when I do the Sandhi Chedam, which is correct? Haritaha plus Ashwaha or Harit? न, तत्र हरित् अश्वः हरिदश्वः तथा। तत्र जश्वसन्धिः कृतः तावदेव, हरित् अश्वः हरिदश्वः इति। यदि तत्र हरितशब्दः स्यात्, यदि अत्र हरितशब्दः स्वीकृतः स्यात्, तर्हि तत्र हरिदश्वः इति न भवति,
हरिताश्वः इति भवति। ओ हरितः हरिताश्व ओके हरिताश्वः इति सवर्णदीर्घसन्धिः भवति। हरित इत्यत्र अकारः अस्ति, अश्वः इत्यत्र अकारः अस्ति, तत्र सवर्णदीर्घः भवति। हरिताश्व ओके ನಮಸ್ಕಾರ ನಮಸ್ಕಾರ. ನಮಸ್ಕಾರ. ಅಂದ್ರೆ ಶಂಭೋಹೋ ಅಂತ ಹೇಳಿದ್ರೆ ಶಂ ದಾಸ್ಯತಿ ಅಂದ್ರೆ ಸಮಾಧಾನ ಕೊಡುವವನು ಆ ರೀತಿಯ. ಶಂ ಅಂತಂದ್ರೆ ಮಂಗಲ ಶುಭ ಅಂತ. ಶಂ ಅಂದ್ರೆ ಮಂಗಲ. ಶಂ ಇತ್ಯುಕ್ತೆ ಮಂಗಲಂ ಇತ್ಯರ್ಥಃ. ಮಂಗಲಂ ಕೊಡುವವನು ಶಂಭೋಹು. ಹೌದು. ಸರಿ ಸರಿ, ಧನ್ಯವಾದः. This Shambhu, Shamkaraha, all these padams refer to Samanam. Shankara na Shiva. Yes. Okay, here but Shambhu refers to Aditya. Yes, here Shambhu is used for Aditya. Okay. इत्युक्ते तत्र किमर्थम् एवं वदन्ति इत्युक्ते सर्वेषामपि देवानां यत् पात्रमस्ति, यत् रोल् अस्ति, तत् सर्वमपि एषः निर्वहति, सूर्यः निर्वहति इति कारणेन. शङ्करः किं करोति? शं करोति इत्युक्ते मङ्गलं करोति सर्वेषां. सूर्यः अपि सर्वेषां मङ्गलं करोति इति कारणेन सूर्योऽपि शङ्करः. वह्नेः कार्यं किं? तत्र दहति, सूर्योऽपि दहति. न केवलं दहति, तत्र अग्नेः यद्यत् पचति, तत्र लोके वस्तूनां पाकं करोति, वस्तूनि पचति. सूर्योऽपि स्वकिरणैः स्वातपेन वस्तूनि पचति इति कारणेन सूर्यः वह्निस्वरूपः. इत्युक्ते वह्नेः यत् कार्यमस्ति तत् कार्यं सूर्यः अपि निर्वहति. वायोः यत् कार्यमस्ति, वायुः जनानां प्राणं धारयति, तथैव सूर्योऽपि करोति. अतः सूर्यः वायुः इति. अतः अत्र किमर्थं सर्वैः देवैः सह एतस्य एकीभावं कल्पयन्ति इत्युक्ते सर्वेषामपि देवानां तत्तद्देवानां यत् कार्यं यद्यदस्ति तानि कार्याणि सूर्यः करोति इति कारणेन. For this Ghagapusha, that Ghagaha, we have two here. Here it refers to Aditya or Surya, yes, and it also has a connotation of Pakshi. Pakshi, yes. But yes. When you take the Vigravahakya for Ghagaha as derived from Gham Akasham, and when the meaning is Pakshi, is the Vigrahavakyam different for Ghagaha? No. Vigrahavakyam is the same. Vigrahavakyam is the same. Kham khe gachanti iti khagaha. Khe gachati iti khagaha. Samanam. Vigrahavakyam samanam. Okay. Khe gachati iti khagaha. Khagaha. That which travels in the sky. The sky, okay. तत्र पक्षी अपि भवितुमर्हति, सूर्योऽपि भवितुमर्हति. Okay. But generally Vigrahavakyams are the same only, even if the meanings are different. सत्यं, कदाचित् भवति तथा. तत्र यथा अब्जः इति शब्दः अस्ति. अब्जः इत्यस्य चन्द्रः इत्यपि अर्थः अस्ति, कमलम् इत्यपि अर्थः अस्ति. अप् इति तत्र शब्दः, तथैव ज इति शब्दः. अप् इत्युक्ते जलं, तत्र आपः इति प्रथमाविभक्तौ बहुवचनान्तं रूपं. तत्र यः जायते सः चन्द्रः अपि भवति, तथैव तत्र यत् जायते तत् कमलमपि भवति. कमलमपि जले जायते, चन्द्रः अपि जले जातः, इत्युक्ते समुद्रे जातः इति कारणेन. अतः अप्सु जायते इत्येव तत्र उभयत्रापि विग्रहवाक्यं. तर्हि अप्सु ये जायन्ते ते सर्वेपि अब्जाः भवितुमर्हन्ति वस्तुतः, किन्तु कुत्रचित् रूढिः भवति. रूढ्या कुत्रचिदेव वयं प्रयोगं कर्तुं शक्नुमः. व्युत्पत्त्या बहवः अर्थाः प्राप्यन्ते,
बहुषु अर्थेषु अब्जः इत्यस्य प्रयोगः भवितुमर्हति व्युत्पत्त्या, किन्तु रूढ्या केवलं चन्द्रे तथा च कमले इत्येवम् उभयत्रैव अब्जः इत्यस्य प्रयोगः क्रियते। चन्द्रः इत्यस्मिन् अर्थे अब्जः इति पुंलिङ्गे, कमलम् इत्यर्थे अब्जम् इति नपुंसकलिङ्गे प्रयुज्यते। अतः विग्रहवाक्यं समानं भवति। Like Neelakantah, it can mean both peacock and सत्यं Lord Shiva. सत्यं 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 सत्यम् उभयत्रापि नीलकण्ठः इत्यत्र नीलः कण्ठः यस्य सः यस्य सः नीलकण्ठः इत्येव। अस्तु, किञ्चित् अग्रे पठामः। अनन्तरमपि सन्देहान् प्रष्टुं शक्नुवन्ति, चिन्ता नास्ति। अग्रिमः श्लोकः। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः। अन्यानि कानिचन विशेषणानि तस्य। हिरण्यगर्भः, हिरण्यं गर्भे यस्य सः, तत्र पूर्वं हिरण्यरेताः इति पदमागतं खलु। हिरण्यमेव रेतः यस्य सः हिरण्यरेताः इति। रेतः इत्युक्ते वीर्यम् इत्यर्थः। अतः हिरण्यं रेतः यस्य सः हिरण्यरेताः। तत्र रेतः इति सकारान्तशब्दः, रेतस्, रेतः रेतसी रेतांसि। अत्र हिरण्यगर्भः इत्यत्र हिरण्यं गर्भे यस्य सः इति वक्तव्यम्। यस्य गर्भे हिरण्यमस्ति सः हिरण्यगर्भः इति। हिरण्यं गर्भे यस्य सः। हरि ओम्, श्रूयते खलु? आं महोदय, श्रूयते। अस्तु, यतोहि मध्ये दूरवाणी आगता, एतत् चलति वा न वा इति सन्देहः जातः मम। एवञ्च हिरण्यगर्भः इति एकं विशेषणं। शिशिरः, शिशिरः इत्युक्ते तत्र वस्तुतः शिशिरः इति शब्दस्य शैत्यम् इत्यर्थः अस्ति, शीतः इत्यपि अर्थः अस्ति। अग्रे शिशिरनाशनः इति तस्य एकं नाम अस्ति, किन्तु इदानीम् अत्र शिशिरः इत्येव पदं प्रयुज्यते। एतत् कथम् एवं काण्ट्रडिक्षन् कथम् इत्युक्ते, सूर्यः शिशिरः कदाचित् भवितुमर्हति। कदा इत्युक्ते यदा सः, अत्र इदानीं विवरणे उक्तमस्ति अत्रैव, वृष्टेः कारणीभूतः अपि सूर्यः एव। सूर्यस्य तापेनैव जलं बाष्पीभवति, पश्चात् तदेव जलं सूर्यः वर्षति वृष्टिकाले। एवञ्च वृष्टिद्वारा जगतः शैत्यं जनयति, जगत् शीतलं करोति इति कारणेन सूर्यः शिशिरः इति तस्मिन् अर्थे स्वीक्रियते। पुनः शिशिरः इति शब्दस्य शीतः इत्यर्थः, इत्युक्ते शैत्यम् इत्यर्थः। तस्य नाशनं यः करोति सोऽपि सूर्यः एव। अतः शिशिरनाशनः इत्यपि तस्य विशेषणत्वेन अत्र उक्तम् एतस्य श्लोकस्य अन्ते। अतः सूर्यः शिशिरोऽपि भवति, शिशिरनाशनः अपि भवति। अनन्तरं तपनः, यः लोकं तपति सः तपनः। तपति इति तपनः। तपति इत्युक्ते दहति, उष्णीकरोति, उष्णतां जनयति। भास्करः, भासः करः भास्करः, पूर्वम् अस्माभिः दृष्टं। रविः, तस्य प्रसिद्धं पदम्। अग्निगर्भः, अग्निः गर्भे यस्य सः अग्निगर्भः इत्युक्ते तस्य सूर्यस्य अन्तः तथा औष्ण्यं भवति, तेन कारणेन अग्निगर्भः इति उच्यते। अदितेः पुत्रः, तत्तु पूर्वम् अस्माभिः। शङ्खः,
शङ्खः इत्यपि तस्य पुनः अन्यदेकं पदम्। अत्रापि पुनः शम् इति शब्देनैव एतदपि आगतं। तत्र शम्भुः शङ्करः इत्यत्र यथा शम् इति शब्देन आगतं, एते सर्वे शब्दाः शम् शब्दात् निष्पन्नाः, तथैव येषु अपि शब्दः तस्मादेव निष्पन्नः। पुनः शिशिरनाशनः अस्माभिः दृष्टमेव। अनन्तरं व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनमित्रः विन्ध्यवीथीप्लवङ्गमः। व्योमनाथः, व्योम्नः नाथः। तत्र व्योम इति नकारान्तशब्दः, व्योम व्योमनि व्योमानि, अतः व्योम्नः इति व्योम्नः नाथः व्योमनाथः इत्युक्ते तत्र आकाशे सः एव अधिपतिः इति कारणेन व्योमनाथः इत्युक्ते आकाशं। तमोभेदी, तमसः भेदनं यः करोति सः तमोभेदी। तमोभेदी नकारान्तशब्दः, तमोभेदी तमोभेदिनौ तमोभेदिनः, तमः भेदयति इति। ऋग्यजुस्सामपारगः, ऋग्यजुस्साम्नां पारगः ऋग्यजुस् इत्युक्ते ऋग्वेदस्य यजुर्वेदस्य सामवेदस्य च पारं यः गतवान् सः इत्यर्थः। तत्र ऋग्यजुस्साम्नाम् इति आदौ द्वन्द्वसमासः करणीयः। ऋक् च यजुश्च साम च ऋग्यजुस्सामानि तेषां ऋग्यजुस्साम्नाम् इति तत्र षष्ठी तत्पुरुषसमासः करणीयः आदौ। इत्युक्ते षष्ठी तत्पुरुषसमासः न, क्षम्यतां, समासः द्वन्द्वसमासः आदौ तत्र करणीयः। तेषां ऋग्यजुस्साम्नां पारगः इति अत्र षष्ठी तत्पुरुषसमासः करणीयः। ऋक् च यजुश्च साम च ऋग्यजुस्सामानि इत्यत्र द्वन्द्वसमासः। ऋग्यजुस्साम्नां पारगः ऋग्यजुस्सामपारगः इत्यत्र षष्ठी तत्पुरुषः। घनवृष्टिः, घनावृष्टिः सह घनवृष्टिः इत्युक्ते घनं वर्षति, अत्यधिकां वृष्टिं ददाति इति कारणेन घनवृष्टिः। अपां मित्रः इत्युक्ते जलस्य मित्रः। वस्तुतः मित्रः इति लोके फ्रेंड इत्यस्मिन् अर्थे नपुंसकलिङ्गे प्रयुज्यते। तत्पदं पुंलिङ्गे न प्रयुज्यते, अपि तु मित्रम् इति नपुंसकलिङ्गे एव प्रयुज्यते। किन्तु अत्र वाचकत्वेन यदा प्रयुज्यते तदा मित्रः इति पुंलिङ्गे प्रयुज्यते। अतः पुंलिङ्गे प्रयोगः केवलं सूर्यमुद्दिश्य, अन्ये सर्वेपि मित्राणि भवन्ति। सूर्यः एकः एव अनन्तरं विन्ध्यवीथी प्लवङ्गमः इत्युक्ते विन्ध्यपर्वतद्वारा सः गच्छति इति तत्र तस्य आधारेण पदं प्रयुज्यते। वीथी इति शब्दस्य मार्गः इत्यर्थः। विन्ध्या वीथी यस्य सः विन्ध्यवीथी। ततः परं प्लवङ्गमः,
तत्र प्लवङ्गमः इति शब्दस्य वानराः इति अर्थः अस्ति। वानरः इव यः स्वस्य दिशं परिवर्तयति तादृशः इत्येतस्मिन् अर्थे प्लवङ्गमः इति सूर्यमुद्दिश्यापि वदन्ति। वस्तुतः प्लवङ्गमः इति शब्दस्य वानरः इत्यर्थः, किन्तु अत्र सूर्यः अपि तादृशं सूर्यस्यापि अस्ति इति कारणेन सूर्योऽपि प्लवङ्गमः इति उच्यते। अग्रिमान् श्लोकान् वयम् अग्रिमसप्ताहे पठामः। अस्ति चेत् कृपया पृच्छन्तु, तत् दृष्ट्वा वयं समापयितुं शक्नुमः। नमस्कारः महोदय। नमस्कारः। ಈ ಪಿಂದ್ಯಬೀದಿ ಪ್ಲವಂಗಮಃ अन्य अर्थः अस्ति। विन्ध्यवीथि इत्युक्ते सुषुम्नामार्गं। सुषुम्नामार्गे भक्ताः तारयति इति विन्ध्यवीथि प्लवङ्गमः। मोक्षं ददाति सूर्यः। ಇದು ಒಂದು ನಮ್ಮ షణ్ముగ శర్మ గారు సామవేదం షణ్ముగ శర్మ గారి ప్రవచనంలో చెప్పింది। तथा भवितुमर्हति। तथा विन्ध्यवीथि प्लवङ्गमः इति, तर्हि विन्ध्यवीथि प्लवङ्गमः इति एकं पदम् इति स्वीकरणीयम्। एकमेव समस्तपदम् इति। विन्ध्यवीथि प्लवङ्गमः इति एकमेव समस्तपदम् इति एवं स्वीकरणीयम्। इत्युक्ते तत्र योगसम्बद्धः अर्थः तत्र वक्तव्यः। तत्र मम योगशास्त्रस्य तथा विज्ञानं नास्ति। इत्युक्ते तत्र इडा पिङ्गळा सुषुम्ना इत्येवं नाड्यः सन्ति खलु, तदाधारेण तत्र उच्यते एवं। तस्य मम तथा ज्ञानं नास्ति, तदनुसारं तत्र अर्थः द्रष्टव्यः। अन्यत् किमपि? नास्ति महोदय, शङ्का नास्ति। नास्ति वा? अस्तु, तर्हि समापयामः। अस्तु महोदय। अग्रिमकक्षायां तर्हि पठामः। अत्र शान्तिमन्त्रं उक्त्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः। शुभरात्रिः सर्वेभ्यः। शुभरात्रिः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः।